ॐ श्रीमात्रे नमः। सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौळीस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यां मणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्करक्तचरणा ध्यायेत् परामम्बिकाम्। ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत्तेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपना मलिकचुम्बिकस्तूरिका समन्दहसितेक्षणा सशरचापपाशाङ्कुशा अशेषजनमोहिनी मरुणमाल्यभूषा वरा जपाकुसुमभासुरा जपविधौ स्मरेदम्बिका अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापा अनिमादिभिरावृता मयूखैः अहमित्यैव विभावये भवानीम्। ॐ श्रीमात्रे नमः। ॐ श्रीमात्रे नमः। ॐ श्रीमात्रे नमः।